नमस्ते प्रिय प्रेक्षकाः। अत्र अहं श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्धृतः 36 श्लोकः पठामि। निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पावमेवाश्रयेदस्मान् हत्वैतान् आददायिनः। अथ श्लोकस्य अस्य पदच्छेदः। निहत्य धार्तराष्ट्रान् नः का प्रीतिः स्यात् जनार्दन पापम् एव आश्रयेद् अस्मान् हत्वा एतान् आददायिनः। अथ श्लोकस्य अस्य अन्वयः। हे जनार्दन, धार्तराष्ट्रान् निहत्य नः का प्रीतिः स्यात् आददायिनः अपि एतान् हत्वा अस्मान् पापम् एव आश्रयेत्। अथ श्लोकस्य अस्य सारांशः। स्वबन्धून् युद्धभूमौ स्वबान्धवान् पितॄन् पितामहान् श्यालान् दृष्ट्वा अर्जुनः कृष्णं प्रति इत्थं ब्रवीति। हे कृष्ण, युद्धे दुर्योधनादीन् हत्वा अस्माकं कथं मोदं लभेत? यद्यपि ते आददायिनः वधार्हाः सन्ति तथापि तेषां हननम् अस्माकं पापं वर्धयति। एषः एव अस्य श्लोकस्य सारांशः। धन्यवादः।